अथ श्रीमहाभारते विराटपर्वणि वैवाहिकपर्वणि चतुष्षष्ठितमोऽध्यायः। वैशम्पायन उवाच, ततो राज्ञः सुतो ज्येष्ठः प्राविशत् पृथिवीञ्जयः, सोऽभिवाद्य पितुः पादौ धर्मराजमपश्यत। सतं रुधिरसंसिक्तम् अनेकाग्रमनागसं भूमावासीनमेकान्ते सैरन्ध्र्यासमुपस्थितं, ततः पप्रच्छ पितरं त्वरमण इवोत्तरः, केन यन्ताडितो राजन् केन पापमिदं कृतं। विराट उवाच, मया यन्ताडितो जिह्मो न चाप्येतावदर्हति, प्रशस्यमानेयं शूरे त्वयि षण्ढं प्रशंसति। उत्तर उवाच, अकार्यन्ति कृतं राजन् क्षिप्रमेव प्रसाद्यतां, मात्वा ब्रह्मविषं घोरं समूलमपि निर्दहेत्। वैशम्पायन उवाच, सपुत्रस्य वचः श्रुत्वा विराटो राष्ट्रवर्धनः क्षमयामास कौन्तेयं भस्मच्छन्नमिवानलं, क्षमयन्तन्तु राजानं पाण्डवः प्रत्यभाषत। चिरं क्षान्तमिदं राजन् न मन्युर्विद्यते मम, यदि एतत् पतेद्भूमौ रुधिरं मम नस्ततः। स राष्ट्रस्त्वं महाराज विनश्येथा न संशयः, न दूषयामि ते राजन् यच्च हन्याददूषकं। बलवन्तं महाराज क्षिप्रन्दारुणमाप्नुयात्, शोणिते तु व्यतिक्रान्ते प्रविवेश बृहन्नला। अभिवाद्य विराटं च कङ्कं चाप्युपतिष्ठत तिष्ठत, क्षमयित्वा तु कौरव्यं रणादुत्तरमागतं। प्रशंसतो मत्स्यशृण्वतः सव्यसाचिनः, त्वया दायादवानस्मि कैकेयी नन्दिवर्धन। त्वया मे सदृशः पुत्रो न भूतो न भविष्यति, पदं पदसहस्रेण यश्चरन्नापराध्नुयात्। तेन कर्णेन ते तात कथमासीत् समागमः, मनुष्यलोके सकले यस्य तुल्यो न विद्यते। यः समुद्र इवाक्षोभ्यः कालग्निरिव दुःसहः, तेन भीष्मेण ते तात कथमासीत् समागमः। आचार्यवृष्णिवीराणां पाण्डवानां च यो द्विजः, सर्वक्षत्रस्य चाचार्यः सर्वशस्त्रभृताम्बरः, तेन द्रोणेन ते तात कथमासीत् समागमः। आचार्यपुत्रो यशूरः सर्वशस्त्रभृतामपि, अश्वत्थ
तथामेति विख्यातः कथन्ते न समागमः रणे यं प्रेक्षसीदन्ति ऋतस्वावणिजो यथा कृपेण तेन ते तात कथमासीत् समागमः पर्वतं योऽभिविध्येत राजपुत्रो महेशुभिः दुर्योधनेन ते तात कथमासीत् समागमः उत्तर उवाच न मया निर्जिता गावो न मया निर्जिताः परे कृतं तु कर्म तत्सर्वं देवपुत्रेण केनचित् स हि भीतन्द्रवन्तं मां देवपुत्रोऽन्यवारयत् स चातिष्ठद्रथोपस्थे व्रज्रहस्तनिभे भूयुवा तेन ता निर्जिता गावस्तेन ते कुरवो जितः तस्य तत्कर्म वीरस्य न मया तात तत्कृतं स हि शारद्वतं द्रोणन् द्रोणपुत्रञ्च वीर्यवान् सूतपुत्रञ्च भीष्मञ्च चकारविमुखांशरैः दुर्योधनञ्च समरे सनागमिव यूथपं प्रभग्नाम् अब्रवीद्भीतं राजपुत्रं महाबलं न हास्ति न पुरे त्राणन् तव पश्यामि किञ्चन व्यायामेन परीप्सस्व जीवितं कौरवात्मज न मोक्षसे पलायस्त्वं राजन् युद्धे मनः कुरु पृथिवीं भोक्षसे जित्वा हतो वा स्वर्गमाप्स्यसि सनिवृत्तो नरव्याघ्रो मुञ्चन् वज्रनिभांशरान् सचिवैः संवृतो राजा रथेनाग इव श्वसन् तत्र मे रोमहर्षो भू दूरस्तम्भश्च मारिष यदभ्रघनसङ्काशम् अनीकं व्यधमच्छरैः तत्प्रणुद्य रथानीकं सिंहसंहननो युवा कुरुंस्तान् प्रहसन् राजन् वासांस्यपहरद्बली एकेन तेन वीरेण षड्रथाः परिवारिताः शार्दूलेनेव मत्तेन मृगास्तृण च रावणे विराट उवाच क्व स वीरो महाबाहुर्देवपुत्रो महायशः यो मे धनमवाजयिषीत् कुरुभिर्ग्रस्तमाहवे इच्छामि तमहं द्रष्टुम् अर्चितुं च महाबलं येन मे त्वञ्च गावश्च रक्षिता देवसूनुना उत्तर उवाच अन्तर्धानं गतस्तात् देवपुत्रः प्रतापवान् सतश्वो वा परश्वो वा मन्ये प्रादुर्भविष्यति वैशम्पायन उवाच एवमाख्यायमानन्तु छन्नं सत्रेण पाण्डवं वसन्तं तत्र न ज्ञासीत् विराटः पार्थमर्जुनं ततः पार्थोऽभ्यनुज्ञातो विराटेन महात्मना प्रददौ तानि वासांसि विराटदुहितुः स्वयम् उत्तरा तु महार्हाणि विविधानि तनूनि च प्रतिगृह्याभवत्प्रीता
तानि वासांसि भामिनी मन्त्रयित्वतु कौन्तेय उत्तरेण रहस्तदा इति कर्तव्यतां सर्वां राजन्यथ युधिष्ठिराय ततस्तथा तद्व्यदधात् यथावत् पुरुषर्षभ सह पुत्रेण मत्स्यस्य प्ररुष्टो भरतर्षभः इति श्रीमहाभारते विराटपर्वणि वैवाहिकपर्वणि चतुष्षष्ठितमोऽध्यायः।